मित्राणि नमस्कारः। दशमकक्ष्यायाः मणिकासंस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं चतुर्थपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति नास्ति त्यागसमं सुखम्। मित्राणि, प्रथमे भागे वयं पठितवन्तः यत् राजा विचारयति ते दानवीराः सौभाग्यशालिनः भवन्ति ये स्व अङ्गानि अपि याचकेभ्यः यच्छन्ति इति। अग्रे किं जातम् इति अस्य पाठस्य अग्रिमं भागं पठित्वा जानीमः। अधुना प्रथमं वाक्यं पश्यामः। राज्ञी एवं विचारयति सति तस्य दानशीलतां परीक्षितुं देवाधिपतिः शक्रः नेत्रहीनयाचकस्य रूपं धारयित्वा तत्पुरतः अवदत्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। राज्ञी इत्यत्र राजन् इति नकारान्तपुंलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति, अर्थात् बोधिसत्त्वे। एवम् इति अव्ययपदम् इत्थम् इत्यर्थं बोधयति। विचारयति इत्यत्र वि उपसर्गः चर धातुः शत्रुप्रत्ययः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् विचारं कुर्वति। सति इत्यत्र अस् धातुः शत्रुप्रत्ययः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् रहने पर इति हिन्द्याम्। तस्य इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् राज्ञः। दानशीलताम् इत्यत्र दानशीलता इति आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् उदारगुणम्। परीक्षितुम् इत्यत्र परि उपसर्गः ईक्ष् धातुः तुमुन् प्रत्ययः अव्ययपदम् अस्ति, परीक्षां कर्तुम् इत्यर्थः। देवाधिपतिः इत्यत्र देवाधिपति इति इकारान्तपुंलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् देवानाम् अधिपतिः। शक्रः इत्यत्र शक्र इति अकारान्तपुंलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् इन्द्रः। नेत्रहीनयाचकस्य इत्यत्र नेत्रहीनयाचक इति अकारान्तपुंलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, अर्थात् दिव्याङ्गभिक्षुकस्य। रूपम् इत्यत्र रूपा इति अकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, वेषम् इत्यर्थः। धारयित्वा इत्यत्र धृयधातुः क्त्वा प्रत्ययः च वर्तते, अर्थात् धारणं कृत्वा। तत्पुरतः इत्यत्र तस्य पुरतः, अर्थात् राज्ञः बोधिसत्त्वस्य समक्षम्। अवदत् इत्यत्र वद् धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उक्तवान्। अधुना अस्य वाक्यस्य भावम् अवगच्छामः। अवदत् अर्थात् उक्तवान्। कः अवदत्? शक्रः अवदत्। शक्रः कः अस्ति? शक्रः देवाधिपतिः अस्ति। देवाधिपतिः शक्रः कुत्र अवदत्? देवाधिपतिः शक्रः तत्पुरतः, अर्थात् बोधिसत्त्वस्य पुरतः अवदत्। देवाधिपतिः शक्रः
किं कृत्वा तत्पुरतः अवदत्? देवाधिपतिः शक्रः नेत्रहीनयाचकस्य रूपं धारयित्वा तत्पुरतः अवदत्। देवाधिपतिः शक्रः नेत्रहीनयाचकस्य रूपं धारयित्वा तत्पुरतः किमर्थम् अवदत्? तस्य अर्थात् बोधिसत्त्वस्य दानशीलतां परीक्षितुं देवाधिपतिः शक्रः नेत्रहीनयाचकस्य रूपं धारयित्वा तत्पुरतः अवदत्। अधुना अग्रिमं वाक्यं पश्यामः। हे राजन्, भवतः दानवीरताम् आकर्ण्य आशान्वितः भवत्समीपम् आगतोऽस्मि। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। हे राजन् इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य सम्बोधनप्रथमा विभक्तेः एकवचनम् अस्ति। अर्थात् हे महाराजा। भवतः इत्यत्र भवत् इति तकारान्तसर्वनामपुल्लिङ्गशब्दस्य षष्ठीविभक्तेः एकवचनस्य रूपम् अस्ति। अर्थात् बोधिसत्त्वस्य। दानवीरताम् इत्यत्र दानवीरता इति आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति। अर्थात् उदारताम्। आकर्ण्य इत्यत्र आङ् उपसर्गः कर्णधातुः ल्यप्रत्ययः अस्ति। एतत् अव्ययपदं श्रुत्वा इत्यर्थं बोधयति। आशान्वितः इत्यत्र आशान्विता इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति। अर्थात् इच्छायुक्तः। भवत्समीपम् इत्यत्र भवतः समीपम् इति विग्रहः। राज्ञः बोधिसत्त्वस्य पार्श्वे इत्यर्थः। आगतः इत्यत्र आङ् उपसर्गः गम् धातुः पुल्लिङ्गे प्रथमा विभक्तिः एकवचनम् अस्ति। आयातः इत्यर्थः। अस्मि इत्यत्र अस् धातुः लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति। वर्ते इत्यर्थः। मित्राणि, अधुना अस्य वाक्यस्य प्रश्नोत्तराणि पश्यामः। आगतोऽस्मि अर्थात् आगतः अस्मि। कः आगतः अस्ति? याचकः आगतः अस्ति। याचकः कुत्र आगतः अस्ति? याचकः राज्ञः समीपम् आगतः अस्ति। कीदृशः याचकः राज्ञः समीपम् आगतः अस्ति? आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति। किं कृत्वा आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति? आकर्ण्य आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति। किम् आकर्ण्य आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति? दानवीरताम् आकर्ण्य आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति। कस्य दानवीरताम् आकर्ण्य आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति? बोधिसत्त्वस्य दानवीरताम् आकर्ण्य आशान्वितः याचकः राज्ञः समीपम् आगतः अस्ति। अधुना अग्रिमं वाक्यं पश्यामः। देव, रविशशितारामण्डलभूषितं जगत् एतत् कथमिव पश्येयं चक्षुर्हीनः? अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। देव इत्यत्र देव इति अकारान्तपुल्लिङ्गशब्दस्य सम्बोधनप्रथमा विभक्तेः एकवचनम् अस्ति। अर्थात् हे स्वामिन्, रविशशितारामण्डलभूषितम् इत्यत्र रविशशितारामण्डलभूषित इति अकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति।
अर्थात् सूर्यचन्द्रनक्षत्रमण्डलशोभितम्। एतत् इत्यत्र एतद् इति दकारान्तसर्वनामनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् इदम्। जगत् इत्यत्र जगत् इति तकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति। लोकम् इत्यर्थः। चक्षुर्हीनः इत्यत्र चक्षुर्हीन इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् नेत्रहीनः। कथमिव इति अव्ययपदं केन प्रकारेण इत्यर्थं बोधयति। पश्येयम् इत्यत्र दृश्यधातुः विधिलिङ्लकारः उत्तमपुरुषः एकवचनम् अस्ति, अर्थात् पश्यामि। अधुना अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन अवगच्छामः। पश्येयम् अर्थात् पश्यामि। पश्येयम् इति कः वदति? पश्येयम् इति विप्रः वदति। पश्येयम् इति विप्रः कं प्रति वदति? पश्येयम् इति विप्रः बोधिसत्त्वं प्रति वदति। विप्रः बोधिसत्त्वं प्रति किं वदति? विप्रः बोधिसत्त्वं प्रति वदति यत् एतत् जगत् कथमिव पश्येयम् इति। कीदृशम् एतत् जगत् कथमिव पश्येयम् इति विप्रः बोधिसत्त्वं प्रति वदति? रविशशितारामण्डलभूषितम् एतत् जगत् कथमिव पश्येयम् इति विप्रः बोधिसत्त्वं प्रति वदति। अधुना अग्रिमं वाक्यं पश्यामः। राजा उवाच भगवन् भवन्मनोरथं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छामि। आदिश्यतां किं करवाणि? अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् सम्राट् बोधिसत्त्वः। उवाच इत्यत्र वच् धातुः लीट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उक्तवान्। भगवन् इत्यत्र भगवत् इति तकारान्तपुल्लिङ्गशब्दस्य सम्बोधनप्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् हे महाराजा भवन्मनोरथं। भवतः मनोरथम् इति विग्रहः। भवन्मनोरथम् इत्यत्र भवन्मनोरथ इति अकारान्तपुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् विप्रस्य इच्छाम्। पूरयित्वा इत्यत्र पूर्धातुः क्त्वा प्रत्ययः अस्ति। एतत् अव्ययपदं पूर्णं कृत्वा इत्यर्थं बोधयति। अनुगृहीतम् इत्यत्र अनु उपसर्गः ग्रहधातुः क्तप्रत्ययः नपुंसकलिङ्गं द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् उपकृतं। कर्तुम् इत्यत्र क्रोधातुः तुमुन्प्रत्ययः अस्ति। एतत् अव्ययपदं वर्तते, अर्थात् करणार्थम्। इच्छामि इत्यत्र इष् धातुः लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति, अर्थात् वाञ्छामि। आदिश्यताम् इत्यत्र आङ् उपसर्गः दिश् धातुः कर्मणि लोट्लकारः प्रथमपुरुषः एकवचनं वर्तते, अर्थात् आदेशं ददातु। किम् इत्यत्र किम् इति सर्वनामपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् किं कार्यं? करवाणि इत्यत्र कृ धातुः लोट्लकारः उत्तमपुरुषः
एकवचनम् अस्ति, अर्थात् विदधानि मित्राणि। अधुना अस्य वाक्यस्य प्रश्नोत्तराणि पश्यामः। उवाच अर्थात् उक्तवान्। कः उवाच? राजा उवाच। राजा किम् उवाच? राजा कर्तुम् इच्छामि इति उवाच। राजा किं कर्तुम् इच्छति? राजा अनुगृहीतं कर्तुम् इच्छति। राजा कम् अनुगृहीतं कर्तुम् इच्छति? राजा आत्मानम् अनुगृहीतं कर्तुम् इच्छति। राजा किं कृत्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति? राजा पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति। राजा कं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति? राजा मनोरथं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति। राजा कस्य मनोरथं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति? राजा भवतः अर्थात् विप्रस्य मनोरथं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति। राजा विप्रस्य मनोरथं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छति। तदा सः किम् उवाच? राजा उवाच, भगवन्, भवतः मनोरथं पूरयित्वा आत्मानम् अनुगृहीतं कर्तुम् इच्छामि। आदिश्यताम्, किं करवाणि? अधुना अग्रिमं वाक्यं पश्यामः। विप्रः उवाच, यदि भवान् प्रीतः तदा त्वत्तः एकस्य चक्षुषः दानम् इच्छामि, येन मम लोकयात्रा निर्बाधा भवेत्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। विप्रः इत्यत्र विप्र इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् ब्राह्मणः। उवाच इत्यत्र वच् धातुः लिट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उक्तवान्। यदि इति अव्ययपदं वर्तते, अर्थात् चेत्। भवान् इत्यत्र भवत् इति तकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् राजा बोधिसत्त्वः। प्रीतः इत्यत्र प्रीत इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् प्रसन्नः। तदा इति अव्ययपदं तस्मिन् काले इत्यर्थं बोधयति। त्वत्तः इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दस्य पञ्चमी विभक्तेः एकवचनम् अस्ति, अर्थात् युष्मात् बोधिसत्वात्। एकस्य इत्यत्र एक इति संख्यावाचकनित्यैकवचनान्तशब्दस्य षष्ठी विभक्तेः रूपम् अस्ति। चक्षुषः इत्यत्र चक्षुष् इति षकारान्तनपुंसकलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् नेत्रस्य। दानम् इत्यत्र दान इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् समर्पणम्। इच्छामि इत्यत्र इष् धातोः लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति, अर्थात् वाञ्छामि। येन इत्यत्र यद् इति दकारान्तसर्वनामशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् यस्य चक्षुषः माध्यमेन। मम इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् मदीया इत्युक्ते विप्रस्य। लोकयात्रा इत्यत्र लोकयात्रा इति आकारान्तस्त्रीलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् संसारयात्रा।
निर्बाधा इत्यत्र निर्बाधा इति आकारान्तस्त्रीलिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् बाधां विना। भवेत् इत्यत्र भूधातुः विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् भवतु। अधुना अस्य वाक्यस्य भावावबोधनं कुर्मः। इच्छति, कः इच्छति? विप्रः इच्छति। विप्रः किम् इच्छति? विप्रः दानम् इच्छति। विप्रः कस्य दानम् इच्छति? विप्रः चक्षुषः दानम् इच्छति। विप्रः कतीनां चक्षुषां दानम् इच्छति? विप्रः एकस्य चक्षुषः दानम् इच्छति। विप्रः कस्मात् एकस्य चक्षुषः दानम् इच्छति? विप्रः बोधिसत्वात् एकस्य चक्षुषः दानम् इच्छति। विप्रः कदा बोधिसत्वात् एकस्य चक्षुषः दानम् इच्छति? यदा बोधिसत्वः प्रीतः तदा तस्मात् बोधिसत्वात् एकस्य चक्षुषः दानं विप्रः इच्छति। एकस्य चक्षुषः दानेन किं भविष्यति? एकस्य चक्षुषः दानेन लोकयात्रा निर्बाधा भविष्यति। एकस्य चक्षुषः दानेन कस्य लोकयात्रा निर्बाधा भविष्यति? एकस्य चक्षुषः दानेन विप्रस्य लोकयात्रा निर्बाधा भविष्यति। लोकयात्रा इति पदस्य अर्थः कः भवति? लोकयात्रा इति पदस्य अर्थः संसारस्य यात्रा, अर्थात् जीवनगतदैनिकं कार्यम् इति भवति। एतत् वाक्यं विप्रः कं प्रति कथयति? एतत् वाक्यं विप्रः राजानं बोधिसत्वं प्रति कथयति। अस्मिन् वाक्ये निर्बाधा इति पदस्य कः अर्थः अस्ति? अस्मिन् वाक्ये निर्बाधा इति पदस्य अर्थः बाधारहिता, अर्थात् बाधां विना इति अस्ति। अधुना अग्रिमं वाक्यं पश्यामः। तत् श्रुत्वा राजा अचिन्तयत्, लोके चक्षुर्दानं दुष्करमेव, नूनम् ईदृशं दानम् इच्छन् अयं याचकः केनापि प्रेरितः स्यात्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। तत् इत्यत्र तद् इति दकारान्तसर्वनाम नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विप्रस्य वार्ताम्। श्रुत्वा इत्यत्र श्रुधातुः क्त्वा प्रत्ययः अस्ति। एतत् अव्ययपदं वर्तते, अर्थात् श्रवणं कृत्वा। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् सम्राड् बोधिसत्वः। अचिन्तयत् इत्यत्र चिन्त् धातुः णिचि लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् विचारितवान्। लोके इत्यत्र लोक इति अकारान्तनपुंसकलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचनं वर्तते, अर्थात् जगति अथवा संसारे। चक्षुर्दानम् इत्यत्र चक्षुर्दान इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् नेत्रस्य दानम्। दुष्करम् इत्यत्र दुष्कर इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् कठिनम्। एव इति अव्ययपदम् अवश्यम् इत्यर्थं बोधयति। नूनम् इति अव्ययपदं निश्चितम् इत्यर्थं बोधयति। ईदृशम् इत्यत्र ईदृश इति अकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् इत्थम्। दानम् इत्यत्र दान इति अकारान्तनपुंसकलिङ्गशब्दस्य द्वितीया विभक्तेः
एकवचनम् अस्ति, अर्थात् उपहारम्। इच्छन् इत्यत्र इष् धातुः शत्रुप्रत्ययः पुल्लिङ्गे प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् वाञ्छन् अथवा इच्छां कुर्वन्। अयम् इत्यत्र इदम् इति मकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् एषः अथवा विप्रब्राह्मणः। याचकः इत्यत्र याचक इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् भिक्षुकः अथवा याचनकर्ता। केनापि इत्यत्र केन अपि इति विच्छेदः, अर्थात् देवेन अथवा मानवेन। प्रेरितः इत्यत्र प्रेरित इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् प्रेरणां प्राप्तः। स्यात् इत्यत्र अस् धातुः विधिलिङ्लकारः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् भवेत्। मित्राणि, अधुना भावावबोधनं कुर्मः। अचिन्तयत् अर्थात् चिन्तितवान्। कः अचिन्तयत्? राजा अचिन्तयत्। किं कृत्वा राजा अचिन्तयत्? तत् श्रुत्वा राजा अचिन्तयत्। प्रेरितः स्यात्। कः प्रेरितः स्यात्? याचकः प्रेरितः स्यात्। कः याचकः प्रेरितः स्यात्? अयं याचकः प्रेरितः स्यात्। किम् इच्छन् अयं याचकः प्रेरितः स्यात्? दानम् इच्छन् अयं याचकः प्रेरितः स्यात्। कीदृशं दानम् इच्छन् अयं याचकः प्रेरितः स्यात्? नूनम् ईदृशं दानम् इच्छन् अयं याचकः प्रेरितः स्यात्। नूनम् ईदृशं दानम् इच्छन् अयं याचकः केन प्रेरितः स्यात्? नूनम् ईदृशं दानम् इच्छन् अयं याचकः केनापि प्रेरितः स्यात्। दुष्करम् अर्थात् कठिनम्। दुष्करम् इति पदस्य अर्थः कः भवति? दुष्करम् इति पदस्य अर्थः कठिनम् इति अस्ति। किं दुष्करमस्ति? चक्षुर्दानं दुष्करमेव अस्ति। कुत्र चक्षुर्दानं दुष्करमेव अस्ति? इह लोके चक्षुर्दानं दुष्करमेव अस्ति। लोके चक्षुर्दानं कथं दुष्करम् अस्ति? यतोहि इह लोके सर्वाणि अपि वस्तूनि चक्षुषा एव दृष्टिगतानि भवन्ति। चक्षुः विना किमपि कार्यं न भवितुं शक्नोति। अतः अस्य दानं दुष्करं भवति। अर्थात् लोके चक्षुर्दानं दुष्करमेव। नूनम् ईदृशं दानम् इच्छन् अयं याचकः केनापि प्रेरितः स्यात् इति राजा अचिन्तयत्। अधुना अग्रिमं वाक्यं पश्यामः। अथवा भवतु नाम किं बहु चिन्तनेन इति विचार्य राजा अभाषत। भो मित्र, किमेकेन चक्षुषा अहं भवते चक्षुर्द्वयमेव प्रयच्छामि। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। अथवा इति अव्ययपदं वर्तते, अर्थात् अन्यथा। भवतु नाम इति अव्ययपदम् अस्तु नाम इत्यर्थं बोधयति। किम् इत्यत्र किम् इति मकारान्तसर्वनाम नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् क्या इति हिन्द्याम्। बहुचिन्तनेन इत्यत्र बहुचिन्तन इति अकारान्तनपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् अधिकविचारकरणेन। इति अव्ययपदम् एतत् इत्यर्थं बोधयति। विचार्य इत्यत्र वि उपसर्गः चर् धातुः ल्यप्रत्ययः अस्ति, अर्थात् चिन्तयित्वा। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य
प्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् सम्राट् बोधिसत्त्वः। अभाषत इत्यत्र भाषधातुः आत्मनेपदं, लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उक्तवान्। भोमित्र इत्यत्र मित्र इति अकारान्तनपुंसकलिङ्गशब्दस्य सम्बोधनस्य एकवचनम् अस्ति, अर्थात् भो सखे। एकेन इत्यत्र एक इति संख्यावाचनित्यैकवचनान्तशब्दस्य तृतीया विभक्तेः एकवचनस्य रूपम् अस्ति, अर्थात् एक्से इति हिन्द्याम्। चक्षुषा इत्यत्र चक्षुष् इति षकारान्तनपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् नेत्रेण। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् बोधिसत्त्वः। भवते इत्यत्र भवत् इति तकारान्तसर्वनामशब्दस्य चतुर्थे विभक्तेः एकवचनम् अस्ति, अर्थात् तुभ्यम्। विप्राय इत्यत्र विप्र इति अकारान्तपुल्लिङ्गशब्दस्य चतुर्थी विभक्तेः एकवचनम् अस्ति, अर्थात् द्विजाय। चक्षुर्द्वयमेव इत्यत्र चक्षुः द्वयम् एव इति पदविच्छेदः। एतत् अव्ययपदम् अस्ति, अर्थात् नेत्रद्वयमेव। प्रयच्छामि इत्यत्र प्र उपसर्गः, यच्छ धातुः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् ददामि। मित्राणि, अधुना भावावबोधनं कुर्मः। अभाषत अर्थात् अवदत्। कः अभाषत? राजा अभाषत। राजा किं कृत्वा अभाषत? राजा विचार्य अभाषत। राजा किं विचार्य अभाषत? राजा भवतु नाम किं बहु चिन्तनेन इति विचार्य अभाषत। राजा विचार्य किम् अभाषत? भोः मित्र, किमेकेन चक्षुषा अहं भवते चक्षुर्द्वयमेव प्रयच्छामि इति राजा अभाषत। भोः मित्र इति कः कस्मै वदति? राजा विप्राय भोः मित्र इति वदति। अहं प्रयच्छामि इति कः वदति? अहं प्रयच्छामि इति राजा वदति। अत्र भवते इति पदं कस्य कृते उक्तम्? अत्र भवते इति पदं विप्रस्य कृते उक्तम्। राजा विप्राय किं प्रयच्छामि इति वदति? राजा विप्राय चक्षुर्द्वयं प्रयच्छामि इति वदति। अधुना अग्रिमं वाक्यं पश्यामः। राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा अमात्याः विषण्णाः भूत्वा अवदन्, महाराज, अलम् एतावता दुस्साहसेन प्रभूतं धनमेव दीयताम्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। राज्ञः इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् महाराजबोधिसत्त्वस्य। नेत्रदानार्थम् इति अव्ययपदं नेत्रदानं कर्तुम् इत्यर्थं बोधयति। निश्चयम् इति अव्ययपदम् अस्ति, इत्युक्ते निर्णयम्। ज्ञात्वा इत्यत्र ज्ञाधातुः क्त्वा प्रत्ययः अस्ति। एतत् अव्ययपदं वर्तते, अर्थात् अवगम्य। अमात्याः इत्यत्र अमात्य इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् मन्त्रिणः। विषण्णाः इत्यत्र विषण्ण इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् खिन्नाः। भूत्वा इत्यत्र भूधातुः क्त्वा प्रत्ययः वर्तते। अवदन् इत्यत्र वद धातुः लङ्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् उक्तवन्तः। महाराज इत्यत्र
महाराज इति अकारान्तपुल्लिङ्गशब्दस्य सम्बोधनप्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् भोः नृप अथवा हे महाराज बोधिसत्त्व। अलम् इति अव्ययपदं पर्याप्तम् इत्यर्थं बोधयति। एतावता इत्यत्र एतावद् इति दकारान्तपुल्लिङ्गसर्वनामशब्दस्य तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् अतिशयेन। दुस्साहसेन इत्यत्र दुस्साहस इति अकारान्तपुल्लिङ्गशब्दस्य तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् कठिनसाहसेन। प्रभूतम् इत्यत्र प्रभूत इति अकारान्तपुल्लिङ्गविशेषणशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् प्रचुरम् अथवा पर्याप्तम्। धनम् इत्यत्र धन इति अकारान्तनपुंसकलिङ्गविशेषणशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् द्रव्यादिकम्। एव इति अव्ययपदं निश्चयेन इत्यर्थं बोधयति। दीयताम् इत्यत्र दाधातुः कर्मणि लोट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् ददातु। अधुना अस्य वाक्यस्य भावस्पष्टीकरणार्थं प्रश्नोत्तराणि पश्यामः। अवदन् अर्थात् उक्तवन्तः। के अवदन्? अमात्याः अवदन्। अमात्याः कस्य समीपे अवदन्? अमात्याः राज्ञः समीपे अवदन्। अमात्याः किं कृत्वा राज्ञः समीपे अवदन्? अमात्याः राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा राज्ञः समीपे अवदन्। अमात्याः राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा कथं भूत्वा अवदन्? अमात्याः राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा विषण्णाः भूत्वा अवदन्। अमात्याः राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा विषण्णाः भूत्वा किम् अवदन्? अमात्याः राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा विषण्णाः भूत्वा अवदन्, महाराज अलम् एतावता दुस्साहसेन प्रभूतं धनमेव दीयताम् इति। अधुना अग्रिमं वाक्यं पश्यामः। अथ स राजा तान् उवाच, दास्यामीति प्रतिज्ञाय योऽन्यथा कुरुते मनः कार्पण्यानिश्चितमतेः कः स्यात् पापतरस्ततः। अधुना पदच्छेदं पश्यामः। दास्यामि इति प्रतिज्ञाय यः अन्यथा कुरुते मनः कार्पण्य अनिश्चितमतेः कः स्यात् पापतरः ततः। अधुना अन्वयं पश्यन्तु। दास्यामि इति प्रतिज्ञाय यः मनः अन्यथा कुरुते कार्पण्य अनिश्चितमतेः ततः पापतरः कः स्यात्। अधुना भावार्थं पश्यामः। पुण्यात्मनः पुरुषाः यत् कथयन्ति तत् निश्चितमेव कुर्वन्ति। यः पूर्वं किमपि दातुं वचनं ददाति पुनश्च कालानन्तरं न ददामि इति विचारयति सः किं कर्तव्यविमूढः भवति। तस्य मतिः निश्चयं कर्तुं न पारयति। अतः तस्मात् अधिकश्रेष्ठः पापी अन्यः कोऽपि न भवति। अधुना आङ्ग्लार्थं पश्यामः। After promising to give, if one changes the mind later, he being miser-minded, nobody is more sinful than him. अधुना अस्य श्लोकस्य शब्दार्थान् अवगच्छामः। दास्यामि इत्यत्र दाधातुः लृट्लकारः उत्तमपुरुषः एकवचनम् अस्ति, अर्थात् दानं करिष्यामि। इति अव्ययपदं वर्तते, अर्थात् एतत्। प्रतिज्ञाय इत्यत्र प्रति उपसर्गः ज्ञाधातुः ल्यप्रत्ययः अस्ति। एतद् अव्ययपदं वर्तते,
अर्थात् प्रतिज्ञां कृत्वा। यः इत्यत्र यद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् मानवः। अन्यथा इति अव्ययपदं न तथा अथवा विपरीतम् इत्यर्थं बोधयति। कुरुते इत्यत्र कृधातुः आत्मनेपदं लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् करोति। कार्पण्य अनिश्चितमतेः इत्यत्र कार्पण्य अनिश्चितमति इति इकारान्तस्त्रीलिङ्गशब्दस्य पञ्चमी विभक्तेः एकवचनम् अस्ति। कृपणताकारणात् चञ्चलमतिमान् यः तस्मात् इत्यर्थः। कार्पण्येन अनिश्चिता मतिः यस्य असौ कार्पण्य अनिश्चितमतिः, तस्मात् कार्पण्य अनिश्चितमतेः। ततः इति अव्ययपदं तस्मात् इत्यर्थं बोधयति। पापतरः पापतरप् इत्यत्र पापतर इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् श्रेष्ठः पापवान्। कः इत्यत्र किम् इति मकारान्तसर्वनामपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् मनुष्यः। स्यात् इत्यत्र अस् धातुः परस्मैपदं विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् भवेत्। मित्राणि, अधुना भावावबोधनं कुर्मः। अन्यथा कुरुते अर्थात् विपरीतं करोति। किं कुरुते? विपरीतं कुरुते। किं विपरीतं कुरुते? मनः विपरीतम् अर्थात् अन्यथा कुरुते। कः मनः विपरीतं कुरुते? यः कोऽपि मनः विपरीतं कुरुते। किं कृत्वा मनः विपरीतं कुरुते? प्रतिज्ञाय मनः विपरीतं कुरुते। किं प्रतिज्ञाय मनः अन्यथा कुरुते? दास्यामीति प्रतिज्ञाय मनः विपरीतं कुरुते। दास्यामीति प्रतिज्ञाय मनः विपरीतं कुरुते, ततः कः नास्ति? अर्थात् कः स्यात्? दास्यामीति प्रतिज्ञाय मनः विपरीतं कुरुते, ततः पापतरः नास्ति। दास्यामीति प्रतिज्ञाय मनः विपरीतं कुरुते, कस्मात् ततः पापतरः नास्ति? दास्यामीति प्रतिज्ञाय मनः विपरीतं कुरुते कार्पण्यानिश्चितमतेः, ततः पापतरः नास्ति। मित्राणि, एतावता वयं दशमकक्षायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य नास्ति त्यागसमं सुखम् इति चतुर्थपाठस्य द्वितीयं भागं पठितवन्तः। अस्य पाठस्य तृतीयभागस्य अनुशिक्षणे पुनः मिलामः। धन्यवादः।